पावनमचिन्त्यवैभवं तं नरं वक्षि कुञ्जरं मुखे मन्महे किमपि तुन्दिलं महः। शरणं करवाणि शर्मदं ते चरणं वाणि चराचरोपजीव्यं करुणामसृणैः कटाक्षपातैः कुरु माम् अम्ब कृतार्थसार्थवाहम्। शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। विमलपटी कमलपुटी पुस्तकरुद्राक्षसहस्तपुटी कामाक्षि पक्ष्मलाक्षी कलितविपञ्ची विभाति वैरिञ्ची। वागर्थाविव संपृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यज्ञेश अच्युत गोविन्द माधव अनन्त केशव कृष्ण विष्णो हृषीकेश वासुदेव नमोऽस्तु ते। श्रीवाणी गिरिजाश्चिराय ददतो वक्षो मुखाङ्गेषु ये लोकानां स्थितिमावहन्त्य विहता स्त्रीपुंसयोगोद्भवा। ते वेदत्रयमुक्तयस्त्रिपुरुषाः सम्पूजिता वस्तुरैर्भूयासु पुरुषोत्तमाम्बुजभवश्रीकन्धराः श्रेयसे। श्रीयनगौरिनावरकुचल्बकुचित्तमुपल्लविम्प भद्रायितमुक्तियै हरिहरं बहुरूपमुदाल्चि విష్ణురూపాయ నమః శివాయ అని పల్కెడు భక్తజనంబు. ఈ ధ్వని సరిపోదు. శ్రీకృష్ణ శరణం మమ, శ్రీకృష్ణ శరణం మమ, శ్రీకృష్ణ శరణం మమ. నారాయణ వాసుదేవ విష్ణు శ్రీకృష్ణ. అచ్యుతానంత గోవింద మాం పాహి. నారాయణ వాసుదేవ విష్ణు శ్రీకృష్ణ అచ్యుతానంత గోవింద మాం పాహి. వాసుదేవమయమైన ఈ సభా సదస్సు సవినయ నమస్సు సమర్పణ చేసుకుంటూ.